वन्दे संस्कृत मातरम् स्वस्ति श्री शुभकृत नाम संवत्सरस्य ज्येष्ठ शुक्ल द्वादश्याः शनिवासरस्य तदनु द्वाविंशत्युत्तर द्विसहस्रतम वर्षस्य जून एकादश दिनांकस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। अद्यतन वार्ताः। मानवानां चर्म सदृशं रोबो यंत्राणां अपि चर्म सिलिकॉन मूलकेन निर्मातुं जापान वैज्ञानिकाः प्रयोगान् कुर्वन्तः सन्ति। अग्रे एतेन मानवानां रोबो यंत्राणां च मध्ये भेदम् अभिज्ञातुं न शक्नुमः इति। रशिया युक्रेन देशयोः युद्धकारणात् प्रपंचे विद्यमानानां सामान्य प्रजानां गृहस्य नित्य नैमित्तिक चालन व्ययः क्रमशः अभिवर्धितः अस्ति इति ऐक्यराज्यसमितिः ह्यः सूचितवती। भारतस्य प्रधानी श्रीमान् नरेन्द्र मोदी महोदयः ह्यः गुजरात राज्यस्य नवरसित प्रदेशे एएम नायक हेल्थ केयर भवनानां उद्घाटनं कृत्वा भाषणं कुर्वन् गत अष्टवर्षेभ्यः देशे आरोग्य रंगस्य संस्करणाय विशेष रूपेण प्रयत्नं कुर्वन्तः स्मः इत्येवं सूचितवान् आसीत्। प्रमुख तमिल चलचित्राभिनेत्री नयनतारा विघ्नेश शिवन अनयोः द्वयोः विवाहस्य अवसरे परह्यः तमिलनाडु राज्ये विद्यमानाभ्यः एकलक्ष दीन प्रजाभ्यः अष्टादश सहस्राधिकेभ्यः अनाथ बालेभ्यः च विवाह भोजन व्यवस्था कृता आसीत्। आंध्र प्रदेशस्य वित्तकोषानां समितिः अस्मिन् वर्षे कृषकेभ्यः पञ्चषष्टि सहस्राधिक एकलक्षकोटि रूप्यकाणि ऋणरूपेण दातुं ह्यः निर्णयं स्वीकृतवती। तेलंगाणायाः खैरताबाद पंचमुख लक्ष्मी विनायक विग्रहस्य निर्माणार्थं अंकुरार्पणं ह्यः उत्सव निर्वाहकाः कृतवन्तः आसन्। अस्मिन् वर्षे एतं विनायक विग्रहं केवलं मृत्तिकया एव पञ्चाशत् पदोन्नतं निर्मान्ति इति। इति वार्ताः। अद्यतनं सुभाषितम्। सर्पाणां च खलानां च सर्वेषां दुष्टचेतसाम् अभिप्रायाः न सिद्ध्यन्ति तेनेदं वर्तते जगत्। भावः। सर्पाणां मूर्खाणां च आशयाः कदापि न सिद्ध्यन्ति अतः एव इदं जगत् इतोपि अस्ति।